ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथ जगद्बीजाय पुरुषोत्तमाय सपत्निकाय सवाहनाय श्रिया सह विष्णवे नमः। ध्यानं पुष्पाणं समर्पयामि जलपाद्योरुपाद्यं हस्तोरर्घ्यं घे आचमनीयं सर्वाङ्गे स्नानाम् इदं विष्णुर्वे चक्रमे त्रेधा निदधे पदं समूढमसुरे स्वाहा पञ्चनद्यः सरस्वतीमपि यान्ति ससोदशः सरस्वती तु पञ्चधा सोदेशि भवत्सरिता सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगं सर्वतस्मृतवात्यतिष्ठदशाङ्गुलं पुरुष एवेदगु सर्वं जद्भूतं जच भाव्यं उताम्रतत्वशेषानो जदन्नेन तिरोहति एतावान् समहिमातो जायान् स पुरुषः पादो स विश्वभूतानि त्रिपादशामृतं दिवे त्रिपादोर्ध्व उदेत्पुरुषः पादो सिंह भवत् पुनः ततो विह्वङ्व्यक्रामत्शासनानसने अभिततो विराजयत विराजो अधिपुरुषः स जातो अत्यरिचद पश्चात् भूमिमथो पुरः तस्माद्यज्ञान् सर्वहूतः संवृतं बृहदाज्यं पशुंस्तांश्चक्रे वायव्या नारण्याग्राम्याः सजे तस्माद्यज्ञात् सर्वहूतरिचः सामानि छन्दागुंसि जग्निरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो ह जग्निरे तस्मादस्माजाता अजावयः तं जग्नं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयसजे जत्पुरुषं व्यदधुः कदिदा व्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपादा उचेते ब्राह्मणो समुखमास बाहुराजन्यः कृतः ओरो तदसजद्वैश्य पद्भ्याङ्गुक्षोत्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुः प्राणसमुखा नाभ्या आसीदन्तरिक्षगुं शिष्णौ द्यौहौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् जत्पुरुषेण हविखा देवा जग्नमतन्वत वसन्तोषासीदाज्यं ग्रीक्म इद्मः शरदविः सप्ताशा सन्परिदय श्री सप्तसमिदः कृताः देवा जदग्न्यन्तन्वान् अवदनन् पुरुषं पशुं यज्ञेन जग्नमयजन्त देवास्तानि धर्माणि प्रथम ध्यासन्नतिह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्वा भुङ्सुरे स्वाहा जगद्बीजाय पुरुषोत्तमाय सपत्निकाय सवाहनाय श्रिया सह विष्णवे नमः। महाभिषेक स्नानान्ते पुनः शुद्धोदक स्नानं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आसन्नः शेतः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभोरूपाः पार्जन्यः।